गुरुभ्यो नमः हरिः ओम् ओम् अग्निर्होता नो अध्वरे वाजे सम्परिणीयते देवो देवेषु यज्ञियाः परित्रिविष्ट्यध्वरय्यात्यग्निरथिरिव आदेवेषु प्रयोदधते परिवाचपतिः कविर्अग्निर्हव्यान्यक्रमीत् दधद्रत्ना आनि दाशुषे अयञ्यसृञ्जये पुरोदैरिव वाते समिध्यते द्युमाम् अमित्रदम्भनः अस्य भा वीर इव तोऽग्निरीशितमर्त्याः दिग्भजम् भस्य मीढुषाः तमरवन्तम् नसा नसि मरुषन्न दिवः शिशुम् मर्मृज्यन्ते दिवे दिवे बोधद्यन्मा हरिभ्याम् कुमारः सा हरेव्यः अच्छानभूत उदरम् उतत्या यजता हरी कुमारात् सा आहदेव्यात् प्रयता सत्य आददे एष वान् देवाश्विना कुमारः सा आहदेव्यः दीर्घायुरस्तु सोमकः तं युवन्दे एवावश्विना कुमार